बालकः गच्छति, बालकाः गच्छन्ति, अहं गच्छामि, अहं गच्छामि, वयं गच्छामः, वयं गच्छामः, अहं गच्छामि, वयं वयं गच्छामः, अहं खादामि, वयं खादामः, वयं खादामः, अहं वदामि, वयं वदामः। सम्यक्, अहं पठामि, वयं पठामः। उत्तमम्, अहं क्रीडामि, वयं क्रीडामः। अहं लिखामि, वयं लिखामः। अहं पश्यामि, वयं पश्यामः। अहं वदामि, वयं वदामः। अहं पृच्छामि, वयं पृच्छामः। अहं नयामि, वयं नयामः। अहं त्यजामि, वयं त्यजामः। अहं पतामि, वयं पतामः। उत्तमम्, अहं क्रीडामि, वयं क्रीडामः। अहं गच्छामि, वयं गच्छामः। अहं पठामि, वयं पठामः। अहं खादामि, वयं खादामः। अहं पिबामि, वयं पिबामः। अहं मिलामि, वयं मिलामः। अहम् आगच्छामि, वयम् आगच्छामः। उत्तमम्, अहम् उत्तिष्ठामि, वयम् उत्तिष्ठामः। अहम् उपविशामि, वयम् उपविशामः। अहं स्मरामि, वयं स्मरामः। अहं स्थापयामि, वयं स्थापयामः। उत्तमम्, अहं प्रक्षालयामि, वयं प्रक्षालयामः। अहं प्रेषयामि, वयं प्रेषयामः। अहम् आनयामि, वयम् आनयामः। उत्तमम्, अहं गच्छामि, वयं गच्छामः, वाक्यं वदतु। अहं खादामि, हा, वयं खादामः। उत्तमम्, अहं हसामि, वयं हसामः। उत्तमम्, अहम् उत्तिष्ठामि, वयम् उत्तिष्ठामः। उत्तमम्, अहं लिखामि, लिखामि, वयं लिखामः। उत्तमम्, बालकः गच्छति, बालकाः गच्छन्ति, अहं गच्छामि, वयं गच्छामः। उत्तमम्, शिक्षकः पठति, शिक्षकाः पठन्ति, अहं पठामि, वयं पठामः। बालिका खादति, बालिकाः खादन्ति, अहं खादामि, वयं खादामः। उत्तमम्।